మశివాయ స్మరణ సర్వ పాపహరం భోళాశంకరుడైన ఆ శివుణ్ణి మనసారా ప్రార్థిస్తే మన కష్టాలన్నీ పాపాలన్నీ నశిస్తాయన్నది నిజం స్వయంగా వశిష్ట మహర్షి చే రచింపబడిన ఈ దారిద్ర దహన శివ స్తోత్రాన్ని విందాం పటిద్దాం తరిద్దాం ఆ శివకృపకు పాత్రులవుదాం विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय दारिद्रदुःखदहनाय नमः शिवाय गौरिप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्थनाय दारिद्र्यदुःखदहनाय नमः शिवाय दारिद्रदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुःखभवसागरतारणाय ज्योतिर्मयाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्बराय शवभस्मविलेपनाय पालेक्षणाय मणिकुण्डलमण्डिताय मन्दिरपादयुगलाय जटाधराय दारिद्रदुःखदहनाय नमः शिवाय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमाम्बराय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्रदुःखदहनाय नमः शिवाय दारिद्रदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्रदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्याय पुण्यभरिताय सुरार्चिताय दारिद्रदुःखदहनाय नमः शिवाय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तीश्वराय फलदाय गणेश्वराय गीताप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्रदुःखदहनाय नमः शिवाय दारिद्रदुःखदहनाय नमः शिवाय